वीरञ्जमे भयञ्जमे सुगञ्जमे शीरञ्जमे सुषाचमे सुजनञ्जमे ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमण्यवक्तोदेशवे नमः नमस्ते स्तुधन्वने बाहुभ्यामुदते नमः यादैशुशमनमा शमं बभूवते धनुः शिवाचरव्यायानमरयानो रुद्रमृणय यादे रुद्रशिवाग्नोरघ शिवाङ्गिरत्रदाङ्गिरवाहिगं सेः पुरुषं जगतौ शिवेन वदसात्वागिरिशाच्छावदामसि यथा नः सर्वं जगदेक्ष्मकं सुमनासतु अध्यवोधिवक्ता प्रथमो दैव्यो भजतु आम्रो अर्णवधमङ्गलः ये जैवाग्नुरुद्राभिधोरिक्षश्रदाः सहस्रशो वैशामिभ्यो जिघागं सद्भ्यो विष्णुदां पदये नमो नमो समद्भ्यो नक्तञ्जलभ्यः प्रकृन्दानां पदये नमो नमो उष्णीशिने गिरिजराय गुरुञ्जानां पदये नमो नमः वैशमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आजन्मानेभ्यः प्रधानेभ्यश्च मस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः श्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः आव्याघ्नेभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुंहरेभ्यश्च वो नमो नमः मृत्सेभ्यो मृत्सपतिभ्यश्च वो नमो नमः प्रातेभ्यो प्राणपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः